गङ्गः पाण्ड्यदेशस्य प्रसिद्धः लुण्ठाकः। तस्य नाम्नः श्रवणात् एव बालाः भीताः भवन्ति स्म। तस्य बन्धनार्थं बहवः प्रयत्नाः प्रवृत्ताः, किन्तु ते सर्वे व्यर्थाः। एकदा गङ्गः नगरस्य कस्यचित् प्रमुखवाणिजः गृहं लुण्ठयित्वा यदा गच्छन् आसीत्, तदा सैनिकाः तं दृष्टवन्तः। किन्तु गङ्गः अश्वम् आरुह्य धावितवान्। राजधानीसमीपम् अतिक्रम्य सः अश्वात् अवतीर्य एकस्मिन् मन्दिरे निलीय स्थितवान्। अल्पे एव काले पाण्ड्यदेशस्य सेनाधिपतिः उभाभ्यां सैनिकाभ्यां सह तत्र आगतवान्। कोङ्कणदेशस्य गुप्तचराः ततः पूर्वम् एव तत्र उपस्थिताः आसन्। पाण्ड्य-कोङ्कणदेशयोः वैरम् आबहोः कालात् अनुवर्तमानम् आसीत्। गङ्गः शिथिले देवालये निलीय स्थितवान् इति पाण्ड्यदेशस्य सैनिकाः कोङ्कणदेशस्य गुप्तचराः वा न जानन्ति स्म। पाण्ड्यदेशस्य सेनापतिः गुप्तचरेभ्यः एकं पत्रं दत्त्वा उक्तवान्, एतद् भवन्तः स्वराजाय यच्छन्तु। पाण्ड्यदेशे महाराजस्य सूर्यसेनस्य मरणस्य अनन्तरं तत्पुत्रः चन्द्रसेनः राजा जातः अस्ति। सः युद्धतन्त्रादिषु सर्वथा अनभिज्ञः। पाण्ड्यदेशस्य सैन्यविवरणादिकम् एतस्मिन् पत्रे अस्ति। इदानीं पाण्ड्यदेशस्य उपरि आक्रमणं कृतं चेत् जयः सुलभः इति। निलीयस्थितः गङ्गः एतानि वचनानि श्रुत्वा आश्चर्यचकितः। सः विद्युद्वेगेन बहिः आगत्य तत्पत्रं बलात् वशीकृत्य अश्वम् आरुह्य वेगेन राजधानीं प्रति प्रस्थितवान्। गुप्तचराः सैनिकौ च तम् अनुसृतवन्तः। ते गङ्गम् उद्दिश्य खड्गान् क्षिप्तवन्तः। एकः खड्गः गङ्गं व्रणितम् अकरोत्। तस्य शरीरात् रक्तधारा निर्गता, तथापि गङ्गः हताशः न जातः। सः वेगेन गच्छन् राजधानीं प्राप्य कागदं राज्ञे समर्पितवान्। राजानं समग्रं विवरणम् उक्तवान् च। राज्ञः आदेशानुसारं सैनिकाः गुप्तचरान् सेनापतिं सैनिकौ च बद्ध्वा कारागारे स्थापितवन्तः। ततः राज्ञः मनसि सन्देहः उत्पन्नः। गङ्गः प्राणान् अपि पणीकृत्य देशरक्षार्थं कार्यं कृतवान्, किन्तु सः लुण्ठकः अपि। एवं स्थिते सः दण्डनीयः उत पुरस्करणीयः इति। एतस्य धर्मसङ्कटस्य कारणतः तेन समग्रायां रात्रौ निद्रा न प्राप्ता। अशान्तमनस्कः सः प्रकोष्ठे इतस्ततः अटितवान्। तदवसरे तेन एकः तालपत्रबन्धः प्राप्तः। सः तम् उद्घाट्य पठितवान्। मरणात् पूर्वं तदीयः पिता शासनसिद्धान्तान् पुत्रनिमित्तं लिखितवान् आसीत् तत्र। तस्य पत्रबन्धस्य प्रथमे एव पृष्ठे लिखितम् आसीत्, देशभक्तितः अपि श्रेष्ठः गुणः कोऽपि नास्ति इति। एतस्य पठनात् राजा इति कर्तव्यतां ज्ञातवान्। ततः तेन सुखेन निद्रा कृता। अनन्तरदिने राजा पूर्णायां सभायां देशद्रोहिणां मरणदण्डनं वहितवान्। परिस्थितिकारणतः लुण्ठकत्वम् अवलम्बितवते गङ्गाय तेन क्षमा दत्ता। शत्रुभ्यः देशं रक्षितवते तस्मै आस्थाने उद्योगः अपि तेन दत्तः।